श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीमद् शारीरकसुप्रभातम् अत्स्यत्रैको विशेषो बुधयति षट्जिल्लक्ष्मणाभ्यां मुनिभ्याम् एकीभूयोति ताभ्यामिव निरुपदिकं सादरं सद्गुरुभ्यां वेदान्तद्वन्द्वमन्त्रत्रयविवृतिमुखे शिक्षितं शान्तिमुख्यैः आद्यं श्रीवीररघ्वीट् शटमतनगुरुं सम्यमीद्रं नमामि। हे देवाधिपहे दयेश्वर विभो वेदेश्वमेधावदे हे योगीन्द्रशठारिमोहनतनो गोपालरक्षामणो काञ्चीपूर्णमनोमृतायितवचो मोचारसापूरित श्रीरामानुजसूक्तिदुग्धजलधेरुत्तिष्ठ सुष्ठुदितं हस्त्यद्रीशत्वयेदं जयदखिलमभूत्सत्पुरा येन भूयो भूयस्यामित्यवेच प्रचुरमिदमभूर्यस्त्वमात्माखिलस्य तादृष्ट्वेदं सकलमिह यथा मुद्विया मृण्मयं स्यात् विज्ञातं हीति वेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् आप्नोति ब्रह्म वित्तत्परमत गगनाद्यात्मनो भूतमात्मा देह प्राणात्मभिन्नः प्रमदमय इहास्त्येष आत्मा न चान्यः सैष त्विच्छन् बहुस्यामीति जगद् सृजत्सोपरिच्छिन्नमोदो हीत्यात्रानन्दवल्ल्यां सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् आदित्यान्तार्नकान्तं कनकमयतनुस्तादृशश्मश्चुकेशः कप्यासाम्भोर्हाक्षो दुरितत उदितो दृश्यते दिव्यरूपः यो सावाच्नीच्यतेऽन्तः श्रुतिमयपुरुषो ब्रह्म तत्तस्य रूपं तद्वद्वयस्येति वेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् आकाशात् सर्वभूतान्यजनिषत् पूराकाशमेवापि यन्ति ज्यायानाकाशयेभ्यः परमयननमपि हेष आकाश एव इत्थं देदीप्यमानाकृतिरखिलजगत्कारणं मोक्षदाता प्राप्यक्षेत्यर्थवेदे सुखशयितसमुत्तिष्ठ सुष्ठुप्रभातं प्राणं सर्वाणि भूतान्यपि समुपविश्यन्येन मज्जुचिहीते सर्वं प्रस्तावमेषा ह्यनुसरति परा देव तेत्यत्र वेदे प्राणादीनस्थितित्वेऽप्यखिल चिदचिदां काष्ठलोष्ठेव भावात् तद्भूमैकान्तभावे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं यज्ज्योतिर्दीप्यते द्योः परमिह पुरुषेऽन्तस्थितज्योतिरेतत् इत्युक्तासीमदीप्ति परमपुरुष एवेति निर्णीतिदक्षे पादो विश्वानि भूतान्यमृतमिह दिवीतोऽवशिष्टा त्रिपादी त्यर्थे छन्दोगवेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं प्राणः प्रज्ञात्मभूतस्तमि मममृतमायुश्च मामित्युपास्वे त्युक्तः प्राणेन्द्ररूपः परमपुरुष एवेति निर्णीतिदक्षे सैषः प्राणः प्रजानमृतमजर आनन्द इत्यन्तरात्मा साधारणतवेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं सर्वं ब्रह्मेदमेतज्जनिलय भृतिकद्वीयुत्पासीत शान्तः ब्रह्मेतत् प्राणदेहं हृदयमयमथाकाशरूपादिभूम इत्थं सर्वत्र लोके तनुभृदवगतं ब्रह्मलक्ष्मीश एवे तेतां शाण्डिल्यविद्याम् अधिशयित रमाश्लिष्ट सुष्ठुप्रभातं ब्रह्मच्छ त्रौदनोत्या निखिलविलयकृत् मुष्टमृत्युपदंशः दुर्दर्शो गूढहार्दः स्वविषयरुचितः शोकहत्यै ह्युपास्यः यष्टूनां सेतुरेषो भयमिह भविनाम् अध्वपारस्वधामा विष्णुर्हेवेति वेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् अक्षाधारो यः ईच्छ पुरुष यः स आत्मेति होवाच चैतत् ब्रह्मेत्याकार वेदेऽमृतमभयमयं वामनिर्भामनिश्च सम्यद्वामश्च चक्षुः स्थितिनियमनवान् ब्रह्मकं ब्रह्मकच्छे त्युक्त्वा त्वय्येव सक्ते सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं पृथ्व्यां तिष्ठन्य येषोऽन्तरा इह यमयत्येनमेषा न वेदे न्यन्तर्यामी य एषोऽमृत इति निगमे कान्वपाठक्रमेण यस्तिष्ठन् सर्वलोकेष्वखिलानि गमय ज्ञात्मनां सोऽन्तरात्मा
तेऽन्तर्यामीति मध्यान्ति न निगमयश योत्तिष्ठ सुष्ठुप्रभातं यो दृश्यत्वादिभूमा विभुरखिल गतं भूतयोन्याक्षरं तत् पश्यन्ति ध्यानिनोमि इति निगमशिरो वेद्य सार्वज्ञभूमे दिव्योर्मूर्तः स ब्रह्मान्तर इह पुरुषो जोच्छराधः परस्यात् तस्मादुत्कृष्ट इत्युत्तर निगमशयात् तुष्ट सुष्ठुप्रभातम् आत्मानं त्वेव वैश्वानरमिं ममधुना येषिनो ब्रूहि तर्हि त्यारम्प्यात्मानमेवं प्रमितमभिविमानश्च वैश्वानरं तं यस्तु उपास्ते सर्वेष्विति निगम समुत्थापके को न आत्मा किं ब्रह्मेत् यत्र वेदे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं यस्मिन्नोतं द्रुपुत्याद्यखिलमपि मनः प्राणयुक्तं त्वमेकं जानीतात्मनमन्या विसृजत गिर एको मृतः सैष सेतुः इत्यर्थार्थवेदे त्वदनुगुणगुणै दृश्यता भावमुखैः पूर्वं निर्णीतभावे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् यत्रान्यन्नेक्षत्रेऽन्यत्र निशमयति नान्याद्विजानाति भूमा सेति छन्दोगवेदे तरति शुचमिमां मात्विद्वीति पुष्टः आचार्यः प्राह नामाद्य समुदवदिकां ब्रह्मदुष्टिं विधाय प्राणात् सत्यज्ञमात्मज्ञमिति बहुसुखोत्तिष्ठ सुष्ठुप्रभातम् एतद्वै अक्षरं त्वद्याभिदधति बुधा गार्ग्यनन्वनसीयो स्थूला दीर्घादिरूपं गगनमुखजगच्चासकं त्वद्विद्धर्तु इत्थं गर्गी श्रुतिस्थाक्षरपदं गमितं दष्टदुष्टं परैरि व्यस्याव्यावृतभूमन् सुखशयितसमुत्तिष्ठ सुष्ठुप्रभातं यस्तु ध्यायेत्रिमात्रं प्रणवम् अभिददत् पुरुषं तं प्रकृष्टं सूर्ये सम्पन्न एषः चपितदुरितः उन्नीयते ब्रह्मलोकं सैतस्माज्जीवपुञ्जात् परतरपुरुषं पश्यतीन्यत्र वेदे वेदो मेधाकरं त्वां वदति सुखशयोत्तिष्ठ सुष्ठुप्रभातं यत्स्वस्यां ब्रह्मपुर्याम् इदमतदहरं पुण्डरीकं हि वेश्म यस्तत्राकाश एषोऽन्तर इह दहरो यत्तदन्तस्तदेव्यं जिज्ञास्यं चेति वेदे ह्यपहतदुरितत्वादिभिस्वामुपास्यं प्राप्तुः सत्ये च भावं वदति सुखशयोत्तिष्ठ सुष्ठुप्रभातं ष्टित्यत्यङ्गुष्ठमात्रः पुरुष इह तथाङ्गुष्ठमात्रोऽन्तरात्मा लोकानां सन्निविष्टो हृदय इह सदा भूतभव्येषितेति इत्थं वेदे मनुष्यैर्हृदयपरिमितं त्वामुपास्यं मनुष्यान् शास्त्रे शक्तांश्च वक्तार्यति सुखशयितोष्टसुष्ठुप्रभातं जीवेनानुप्रविश्य स्थिरचरजगतां नामरूपप्रकाशं कुर्वन् देवादिकानां त्वदिजिगमिषां साधयन् हस्ति ब्रह्माणां ब्रह्मविद्यां प्रति समुपगतौ देवराङ्गैत्यराजौ इत्यत्येन्द्रोपदेशे सुखशयित समुत्तिष्ठ सुष्ठुप्रभातं वस्यादित्यादितिप्रेरुपरि परपदाप्यर्थविद्यासु शक्तिः वस्यादीनामपीतिध्वनयति निगमे ब्रह्मविद्यात्ववादे नैवोदेतास्तमेतैकल इति विलयावस्तध्यानसिद्ध्या कल्पेऽन्यस्मिन् तदाप्तिं फलयति शयितोत्तिष्ठ सुष्ठुप्रभातं रेक्वो जानश्रुतिं प्रत्युपदिशत परं ब्रह्म शूद्रेति हूत्वा ह्यब्रह्मज्ञाननिन्दा जनितषु चमिमां ख्यापयन् शूद्रशब्दः विद्यानर्हं हि शूद्रं वदति तदपि न ब्रह्मणो वेत्तुमर्हेत् इत्थं विद्योपदेशे दृढयति शयितोत्तिष्ठ सुष्ठुप्रभातम् आकाशो नामरूपो विदधदपि हितेऽन्यन्तरा यक्तदेतत् ब्रह्मेत्युक्तो न मुक्तो भवति न हि तयोरेष निर्वाहकः स्यात् जीवेनोपास्य एष प्रकृतगदहराकाश एवात्र सेव्यः व्याकर्ता नामरूपे इति निगमशयोत्तिष्ठ सुष्ठुप्रभातं कादिभ्योऽर्थादिकानां नियमनविषये यः प्रकर्षस्तु दुक्तौ अव्यक्तोक्तं शरीरं न कपिलमतमित्यञ्जत् यूर्ध्ववेदे ज्ञानं यच्चेन्महत्यात्मनि निजवश येच्छान्त आत्मात्यमुञ्चे त्यात्मादेश्वर्यस्तोक्तौ सुखशयित समुत्तिष्ठ सुष्ठुप्रभातम् एकाजां रक्तशुक्लासितभृतमखिलास्तत् स रूपा सृजन्ति एको जुष्टोऽनुशेते हुज इतर इमां भुक्तयोगा भोगां जहाति इत्थं
श्वेताश्चतर्याम् उपनिषदि तथा तैत्तरीयश्रुतौ च ब्रह्मात्मा जैककण्ठ्यां सुखशयितसमुत्तिष्ठ सुष्ठुप्रभातं यस्मिन् पच्चेन्द्रियाणि स्थितमपि गगनं तं तथैवात्ममाने विद्वान् ब्रह्मामृतस्यादमृतमिति पदे कान्ववाद्युक्तवेदे एकाचे पञ्चजन्यव्यवहति घटकाकाशवाग्वाक्यशेष व्यत्यासात् कन्ववेदे सुखशयितसमुत्तिष्ठ सुष्ठुप्रभातं तद्वेदं तर्ह्यपव्याकृतमभवदिति प्रोक्तवेदादसद्धा अग्रे भूतेदित्यप्य सदिति वचसा व्यक्तहेतुत्ववादे आकाशादौ च आत्मा जननकृदुदितस्सो विभक्ताह्यङ्गः सत्त्वेनोक्तस्त्वमेवेत्यवसति शयितोत्तिष्ठ सुष्ठुप्रभातं यो वै बालाक येषां जनकैः नृणां यस्य कर्मैतदेशः ज्ञेयः कौशीतकी श्रुत्युदित इति चितः कर्मणः कारणत्वे प्राप्ते ब्रह्म ब्रुवाणीत्यविदित परब्रह्म कर्तव्यमादेहि कृत्स्यैतस्य चेति त्ववसित शैतोतिष्ठ सुष्ठुप्रभातं द्रष्टव्यः श्राव्य आत्मा मननपदमुपास्योर इत्यत्र वाक्ये जायापत्यादियोगात् पुरुष उदित इत्यत्र बोध्ये मुमुक्षोः मैत्रेयीं याज्ञवल्क्य प्रतिवचनगिरानुत्तमानन्दरूपात् त्वत्तो जायादनीत्याद्यवसित शयितोतिष्ठ सुष्ठुप्रभातम् इत्थं शारीरकाब्दौ शयितमुभयता हेतुमस्यागमान्तैः सर्वैः वाक्यैः प्रतीतं वरदमुरुदयं युष्टुमुद्बोधयित्रा उद्बुद्ध्वा वीररद्वीश्वर शठरिपुणा भिक्षुणा हेमलब्धिर्न्यब्देऽस्मिन् चापमासे दिनगणगणितास्रक्तरासर्वदार्याः योऽसौ मेधाश्रुतादेः दुरधिगमतया न्यायशास्त्रैकयोनिः यश्चासूत्रित्रयीं च परनिरसनतो नेति नेत्याह चैनं वेदालब्धाश्वमेधः करिगिरिशिखरे वीक्षह्यष्टो यदृच्छे सञ्जातं देवराजं वरदमिममहं तत्र हस्ते समीचे इति श्रीमद् शारीरकसुप्रभातं समाप्तम्।